स्वागतम् अत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे धर्मशास्त्र विभागे सहाचार्यपदेन कार्यरतोऽस्मि। अद्य वयं धार्मिक परंपरायाम् आश्रम व्यवस्थायां ब्रह्मचर्याश्रमश्च इति विषयम् आधारीकृत्य व्याख्यानं करिष्यामः। तत्र मानवस्य जीवनम् अनन्यं भवति। संसारे विद्यमानेषु जीवसकलेषु मानवस्य वैशिष्ट्यं तस्य बुद्धि विद्या प्रज्ञा प्रभृति गुणैः प्रतिपाद्यते। जन्मतः आरभ्य मनुष्यः मृत्युं यावत् बहूनि कर्माणि करोति। सः सर्वस्याम् अवस्थायां सर्वाणि कार्याणि कर्तुं क्षमो न भवति। अतः जीवस्य विभिन्नासु अवस्थासु सः भिन्नानि कर्माणि करोति। बाल्यादिषु अवस्थासु कृतानां कर्तव्यानां कर्मणां भेदानुसारं मनुष्यजीवनस्य आवश्यकतानुसारं च मनुष्यः तस्य समग्रं जीवनं भिन्नति। ते च भेदाः भारतीय शास्त्रीय धार्मिक परंपरायाम् आश्रमपदेन अभिधीयन्ते। धार्मिक परंपरायाम् आश्रमः मानव जीवने चत्वारि सोपानानि भवन्ति। तानि सोपानानि एव आश्रमा इति उच्यन्ते। वस्तुतः भारतीय धार्मिक परंपरायाम् एतेषाम् आश्रमाणां महत्वपूर्णं स्थानं वर्तते। जायमान हवै पुरुषः त्रिभिः ऋणैः ऋणवान् जायते इति वैदिकया ऋचा ज्ञायते यत् ऋणवान् जातः मनुष्यः वेदाध्ययन श्राद्धप्रदान यज्ञानुष्ठानादिभिः ऋणमुक्तो भवति। तन्निमित्तञ्च आश्रमेषु अवस्थाय आश्रमानुमोदितानि कर्माणि अनुष्ठीयन्ते। अवस्थाय आश्रमानुमोदितानि कर्माणि अनुष्ठीयन्ते। आश्रम शब्दार्थः आश्रम शब्दः आङ् उपसर्गात् श्रम धातोः घञ् प्रत्यये कृते निष्पद्यते। स च शास्त्रोक्त धर्मविशेषः भवति। अत्र एव मनुष्याः आश्राम्यन्ति स्वं स्वं च तपः आचरन्ति। अयम् अपि आश्रमः मुनीनां वासस्थानम् इत्यपि उच्यते। मेदिनीकोशानुसारं वनं मठश्च अस्य समान्तरौ भवतः आश्रमभेदः। भारतीय धार्मिक परंपरायाम् आश्रमः चतुर्थाः भज्यन्ते। भगवान् मनुः तेषां नामानि ब्रह्मचर्य गारहस्थ्य वानप्रस्थ संन्यास च इति रूपेण कथयति। ब्रह्मचारी गृहस्थश्च वानप्रस्थो यतिस्तथा एते गृहस्थप्रभवा चत्वारो पृथगाश्रमाः। भगवान् याज्ञवल्क्यः अपि अमुम् एव मतं स्वीकरोति। धर्मसूत्रकार गौतम मतानुसारं चत्वारः आश्रमाः सन्ति। ते च ब्रह्मचारी गृहस्थ भिक्षुर्वैखानस इति। गौतम मतानुसारम् आद्याश्रमः ब्रह्मचर्याश्रमः, ततः गृहस्थाश्रमः, ततश्च संन्यासाश्रमः, अन्ते च वानप्रस्थाश्रमः इति। तन्मतानुसारम् आश्रम विकल्प व्यवस्था अपि धार्मिक परंपरायां दृश्यते। यद्वास्तु चत्वारः आश्रमाः सन्ति। ब्रह्मचर्यः गृहस्थः वानप्रस्थः संन्यासश्चेति। आश्रमेषु ब्रह्मचर्याश्रमः मनुष्य शिशुः जन्मान्तरं क्रमशः बाल्यावस्थातः वृद्धिं गत्वा कैशोरावस्थां प्राप्नोति। सा एव अवस्था भावी जीवन निर्माणस्य कृते महत्वपूर्णा भवति। यस्य शिशोः बाल्यावस्था अथवा कैशोरावस्था यावान् शृङ्खलितः भवति
स तावान् एव शृङ्खलितः नागरिकः भवति। साम्प्रतिके युगे सा अवस्था छात्रावस्थापदेन उच्यते। भारतीय धार्मिक परंपरायां तां तु ब्रह्मचर्याश्रम इति कथ्यते। स्मृतिशास्त्रेषु आलोचितेषु चतुर्षु आश्रमेषु ब्रह्मचर्याश्रमः प्रथमः भवति। ब्रह्मचारी शब्दः ब्रह्मचारिणी इति मूलशब्दात् आगतो अस्ति। शब्दोऽयं पुंलिङ्गवाचकः। वेदस्य अध्येता विद्यार्थी ब्रह्मचर्याश्रम पालनकर्ता वा इति पदेन अपि अस्य बोधः भवति। एंग्लो भाषायाम् observing brahmacharya, studying the sacred lore or the Veda is called as a brahmachari. जीवनस्य प्रथमो भागो ब्रह्मचर्यः भवति, यत्र व्यक्तिः गुरुकुले स्थित्वा विद्याध्ययनं करोति। ब्रह्मचारी शब्दः ऋग्वेदे अथर्ववेदे च प्राप्यते। ब्रह्मचर्यस्य चर्चा अपि तैत्तिरीय संहितायां शतपथ ब्राह्मणे सर्वेषु अपि धर्मशास्त्र ग्रन्थेषु दृश्यते। एतेषां ग्रन्थानाम् अध्ययनेन स्पष्टं भवति यत् प्राचीनकाले ब्रह्मचर्य नामकस्य जीवनकालस्य प्रसिद्धिः आसीत्। अस्याम् अवस्थायां शिष्यः गुरोः आचार्यस्य वा अनुशासने संकल्पानुसारं गुरुकुले अतिष्ठत्। वेद विद्या प्रभृतीनाम् अध्ययनेन सह अनेकेषां जीवनस्य मूल्यबोध सम्बन्धीयानां सद्गुणानां शिक्षा अस्मिन् आश्रमे दीयते। अनेन छात्रस्य भावी जीवनं सफलं व्यतीतो भवति, तस्य उत्तरजीवनं च सुखकरं भवति। अतः भारतीय धार्मिक परंपरायां स्मृतिशास्त्रेषु याज्ञवल्क्यादिभिः शास्त्रकारैः ब्रह्मचारी प्रकरण नामकं प्रकरणं संयोजितम्। ब्रह्मचर्याश्रमस्य कालः उपनयन संस्कारानन्तरम् एव बालकस्य प्रवेशः ब्रह्मचर्याश्रमे भवति। वस्तुतः आश्रमोऽयम् उपनयनाद् आरभ्य 25 वर्ष आयुः कालं यावत् सामान्येन भवति। यद्यपि सामान्येन वेद विद्याध्ययन रूपोऽयं कालः भवति, शतायुर्वै पुरुषः इति वचनानुसारं मनुष्यस्य आयुः 100 वर्षाणि भवन्ति। आश्रमाणां संख्यानुसारं 100 वर्षाणि चतुर्धा भज्यन्ते। अस्मात् प्रत्येकस्मिन् भागे 25 वर्षाणि भवन्ति। अतः जन्मनः आरभ्य 25 वर्षाणि यावत् ब्रह्मचर्याश्रमस्य कालः भवति। ततश्च उपनयनानन्तरं स्वसामर्थ्यानुसारं ग्रहणक्षमतानुसारं वा वेदस्य वेदयोः वेदानाम् अध्ययनम् अस्मिन् आश्रमे कर्तुं शक्यते। भगवता मनुना अस्मिन् विषये स्पष्टम् उक्तं यत् वेदान् अधीत्य वेदौ वा वेदं वापि यथाक्रमम् अभिप्लूत ब्रह्मचर्यो गृहस्थाश्रमं मा वसेत् इति। उपनयनानन्तरं यतो हि आश्रमस्य अस्य प्रवृत्तिः भवति, तस्मात् उपनयनस्य कालः ज्ञातव्यः भवन्ति। उपशमन्तात् गुरोः नयनम् आनयनं वेदाध्ययनार्थम् इति उपनयनम्। वेदाध्ययन निमित्तं गुरोः सकाशं शिशुं येन संस्कारेण नियते सः उपनयनः। उपनयनस्य कालविषये महर्षिणा याज्ञवल्क्येन उक्तं यत् गर्भाष्टमे अष्टमे वाब्दे ब्राह्मणस्योपनायनं राज्याम् एकादशे सैके वीसाम् एके यथाकुलम्। भगवान् मनुरपि उपनयनस्य कालविषये कथयति यत् गर्भाष्टमे अब्देकुर्वीत ब्राह्मणस्योपनायनं गर्भादेकादशे राज्ञो गर्भात्तु द्वादशे विशः। अत्र भारतीय धार्मिक परंपरायाम् उपनयनस्य सामान्य काल विषये यथाक्रमेण
अष्टमे एकादशे द्वादशे च वयः क्रमे ब्राह्मण क्षत्रिय वैश्यानाम् उपनयनं भवति इति विचारः वर्तते। स च कालोऽपि याज्ञवल्क्य मतानुसारं विकल्प्यते। उपनयनस्य काम्यकालापि भगवता मनुना उक्तः। तद् यथा ब्रह्मवर्चस कामस्य कार्यं विप्रस्य पंचमे राज्यो बलार्थीनः षष्ठे वैश्यस्येहार्थिनो अष्टमे इति। तत्रैव उपनयनस्य परमावधि विषये अपि भगवान् मनुः स्वमतम् उपस्थापयति। तद् यथा आषोडशाद् ब्राह्मणस्य सावित्री नाति वर्तते, द्वाविंशात् क्षत्रबन्धो चतुर्विंशतेर्विशः इति। यद्वास्तु उपनयनस्य कालविषये अधोलिखित सारिण्यां सूच्यते। भवन्तः ध्यानेन तां सारिणीं पश्यतु। अतः गर्भाधानाद् आरभ्य अष्टमे वर्षे जन्मनो वाष्टमे वर्षे ब्राह्मणस्य उपनयनं भवति। अत्र इच्छया विकल्पः। राज्यां नाम क्षत्रियाणाम् एकादशे, वीशां नाम वैश्यानां सैके एकादशे अर्थात द्वादशे वर्षे उपनयनं भवति। अत्र गर्भादिग्रहणं सर्वत्र एव अनुवर्तते। अर्थात गर्भादेकादशे जन्मनः एकादशे, गर्भादेकादशे जन्मन एकादशे, गर्भाद्वादशे जन्मनः द्वादशे वर्षे यथाक्रमेण क्षत्रिय वैश्ययोः उपनयनं भवति। केषाञ्चन मतानुसारं वंश परम्परानुसारम् अपि कालग्रहणं भवति। अतः उपनयनात् आरभ्य ब्रह्मचर्याश्रमस्य कालः आरभ्यते। स चायं कालः यावदध्ययनं व्याप्तो भवति। सामान्येन च 25 वर्षाणि यावदेव कालस्यास्य व्याप्तिः। ब्रह्मचर्याश्रमाधिकारिणः साधारणतया शास्त्रदृष्ट्या ब्रह्मचर्याश्रमे ब्राह्मण क्षत्रिय वैश्याः अधिकारिणो भवन्ति। उपनयने अधिकारित्वात् उपनयने अपि शारीरदृष्ट्या हीनानाम् अधिकारो नास्ति इति केचन वदन्ति। तत्र प्रयोगपारिजात वचनं यथा ब्राह्मण्यां ब्राह्मणात् जातो ब्राह्मणः स इति श्रुतिः। तस्माच्च षण्ढ वधीरः कुब्ज वामन पंगुषु जडगद्गदरोगार्त शुष्कांग विकलांगिषु मत्तोन्मत्तेषु मूकेषु शयनस्थे निरिन्द्रिये ध्वस्तुपुंस्तेषु चैतेषु संस्काराः स्युर्यथोचितं मत्तोन्मत्तौ न संस्कार्यौ इति केचित् प्रचक्षते। कर्मस्त्वनधिकाराच्च पातित्यं नास्ति चैतयोः तदपत्यं च संस्कार्यम् अपरे त्वाहुरन्यथा इति। अर्थात विकलेन्द्रिय युक्तः ब्राह्मण क्षत्रिय वैश्यापि ब्रह्मचर्याश्रमे अनधिकारिणो भवन्ति। अर्थात स्वस्थाः खलु ब्राह्मण क्षत्रिय वैश्य बालकः यथोक्ताश्च वयः प्राप्ताः ब्रह्मचर्याश्रमाधिकारिणो भवन्ति। ब्रह्मचर्याश्रमस्य उद्देश्यानि कानीति विषये विचारावसरे सामान्यतया संस्काराणाम् उद्देश्यानि कानीति विवेक्तव्यानि भवन्ति। प्रसंगेऽस्मिन् भगवान् मनुः कथयति यत् गार्भै होमैर्जातकर्म चौडं मौञ्जी निबन्धनैः गार्भिकं वैजिकं चैनो द्विजानाम् अपमृज्यते इति। पुनश्च वैदिकैः कर्मभिः पुण्यैः निषेकादिर्द्विजन्मनां कार्यः शरीर संस्कारः पावनः प्रत्यचेह च इति। अपि च शङ्खलिखितौ कथयतः यत् संस्कारैः संस्कृतः पूर्वैः उत्तरैरनुसंस्कृतः नित्यम् अष्टगुणैर्युक्तो ब्राह्मणो ब्राह्मलौकिकः ब्राह्मं पदम् अवाप्नोति यस्मान्नाच्यवते पुनः इति। उपर्युक्तानि उद्देश्यानि यद्यपि सामान्यतः संस्काराणाम् एव कृते उद्दिष्टानि भवन्ति, तथापि
उपनयन संस्कारानन्तरम् एव ब्रह्मचर्याश्रमे प्रवेशार्हत्वात् एतानि उद्देश्यानि ब्रह्मचर्याश्रमस्य भवन्ति। पुनश्च यतो हि उपनयनानन्तरं ब्रह्मचर्याश्रमे प्रविश्यते तत्र च वेदव्रतानि अनुष्ठीयन्ते, तस्मात् वेदव्रतसम्बन्धीयानि उद्देश्यानि अपि ब्रह्मचर्याश्रमस्य भवन्ति। शृङ्खलित ब्रह्मचर्य जीवनम् एव स्वस्थं गृहस्थं जीवनं जनयति। सम्यक् प्रकारेण वेदाध्ययनेन विद्यानाम् अध्ययनेन च अग्रिमजीवनम् अग्रे सारयति ब्रह्मचारी। अस्मिन्नेव आश्रमे स्थित्वा नैतिकमूल्यबोधस्य च शिक्षां कृत्वा व्यक्तित्वविकासद्वारा ब्रह्मचारी राष्ट्रस्य देशस्य च सेवा सुनागरिकरूपेण करोति। अतः एकवाक्येन मूल्यबोधयुक्तः चरित्रवान् नीतिसम्पन्नः विद्वान् सुनागरिकनिर्माणमेव ब्रह्मचर्याश्रमस्य उद्देश्यं भवति। ब्रह्मचर्याश्रमे कर्तव्यानि। ब्रह्मचर्याश्रमः शृङ्खलायाः कालः। अस्मिन्नाश्रमे ब्रह्मचारी भावी जीवनस्य कृते वस्तुतः निर्मितो भवति। अतः कर्तव्यरूपेणात्र बहून्येव कर्माणि भारतीय धार्मिक परंपरायां निर्दिष्टानि सन्ति। तानि एव विचार्यन्ते सम्प्रति। व्यवस्था संस्कारानुष्ठानार्थम् उपनयनात् पूर्वं मण्डपम् एकं निर्मीयते। संस्कारस्य पूर्वदिवसे अनेक पौराणिक विधिविधानानि क्रियन्ते। पूर्वस्मिन् दिवसे गणेश, श्री, लक्ष्मी, धात्री, मेधा, पुष्टि, श्रद्धा, सरस्वती प्रभृतीनां देवीनां पूजनं भवति। पूर्वरात्रौ बालकस्य शरीरं हरिद्रारञ्जितं क्रियते। सा भोजनम् उपनयनात् पूर्वं तस्य परिवारसदस्यैः साकं भोजनं न निषिद्धम् आसीत्, परन्तु अस्य संस्कारस्य अनुष्ठानानन्तरम् एव केनापि सह भोजनं न विधीयते। पूर्वस्मिन् दिवसे पूर्वाह्ने स एव बालकः स्वमात्रा साकं भोजनं करोति। स्नानम् उपनयन दिवसे निर्मिते नूतने मण्डपे आहवनीयाग्निसन्निधौ बालकस्य स्नानं विधीयते। स्नानेन च संस्कार्यस्य बालकस्य मनः देहश्च शुद्धौ स्याताम्। कौपीनं स्नानसमाप्तौ स बालकः अधस्तनेषु अङ्गेषु कौपीनम् एकं धारयेत्। अनेन शिष्टाचारस्य पालनं, शालीनतायाः, आत्मसम्मानस्य च निर्वाहः सम्पद्यते। कौपीनधारणे वैदिकमन्त्रोऽपि विधीयते। एतच्च कौपीनं साण, क्षौम, चीर, कुतपनिर्मितं भवेत्। आपस्तम्भगुह्यसूत्रे अपि उक्तं यथा यदि वासांसि वसिरन् रक्तानि वसिरन् काषायं ब्राह्मणं माञ्जिष्ठं क्षत्रियः हारिद्रं वैश्य इति। मेखला तदनन्तरम् आचार्यः बालकस्य कटिदेशे समन्त्रकं मेखलां बध्नीयात्। मेखला सूत्रैः त्रिगुणवेष्टितः भवेत्। यस्य अर्थः भवति ब्रह्मचारी सर्वदा त्रिभिः वेदैः आवृतो तिष्ठति। मेखला तं ब्रह्मचारिणं गोपायितुं यथा दुष्प्रभावेभ्यः त्रातुम् अपि समर्था भवेत्। मेखला ब्राह्मणस्य मुञ्जनिर्मिता, क्षत्रियस्य धनुर्गुणनिर्मिता, वैश्यस्य ऊर्णसूत्रविशिष्टा भवेत्। यज्ञोपवीतं मेखलाधारणानन्तरम् उपवीतं सूत्रं गृह्णीयात्। यस्य संस्कारे अस्मिन् सर्वाधिकं महत्त्वं विद्यते। धर्मशास्त्र नियमानुसारम् उपवीतं ब्राह्मणस्य कार्पाससूत्रनिर्मितं, क्षत्रियस्य शणनिर्मितं, वैश्यस्य अवीकसूत्रनिर्मितं भवेत्। यथोक्तं मनुना कार्पासम् उपवीतं स्यात्। विप्रस्योर्ध्ववृतं त्रिवृत् साणसूत्रमयं राज्यो
वैश्यस्याविकसूत्रजम् इति पैठिनसिनापि कार्पासं जज्ञोपवीतं सर्वेषां ब्राह्मणस्य उपवीतं श्वेतं क्षत्रियस्य रक्तं वैश्यस्य हारिद्रं भवेत्। उपवीतस्य प्रतिसूत्रं त्रिगुणावृतं भवेत्। त्रिगुणं सूत्रं सत्वो रजो तमो गुणानां प्रतिनिधित्वं करोति। पुनः यत् त्रिगुणावृतं भवति तद् ऋषिऋण देवऋण पितृऋणानि स्मारयति। यः ब्रह्मग्रन्थिः स्थाप्यते स च ब्रह्मा विष्णु शिवानां प्रतीको भवति। ब्रह्मचारी यदा यज्ञोपवीतं धारयति तदानीम् आचार्यः बालकस्य आयुष्य बल तेजसां कृते सूर्यावेक्षणं कारयति। ब्रह्मचारी उपवीतम् एकं धारयति, गृहस्थ उपवीतद्वयं धारयति। आत्मनः निमित्तम् एकं, पत्नी निमित्तं च एकम्। उपवीत धारण मंत्रः पारस्करेण उक्तः। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। शुभकर्मानुष्ठान समये उपवीतिः स्यात्, अर्थात वामस्कन्धोपरि उपवीतं धारयेत्। अशुभकृत्यानुष्ठान काले प्राचीनावीतिः स्यात्, अर्थात दक्षिणस्कन्धोपरि उपवीतं धारयेत्। ऋषितर्पण समये निवीतिः अर्थात कंठदेशे उपवीतं धारयेत्। अजीनं तदनन्तरं ब्रह्मचारी अजीनं धारयेत्। अजीनम् अर्थात मृग अज प्रभृतीनां चर्मनिर्मितं वस्त्रं। मरुद्गणः मृगचर्म धारयति, अतस्तेषां प्रतीकमिदम्। अजीनस्य सर्वथा अभावे कम्बलमपि धारयेदिति आपस्तम्भ धर्मसूत्रे लिखितम् अस्ति। पारस्कर गृह्य सूत्रानुसारं ब्राह्मण उत्तरीय रूपेण कृष्ण मृगचर्म धारयेत्। राजन्योऽपि तथैव वैश्यो अजचर्म अथवा गोचर्म धारयेत्। दण्डः आचार्यः ब्रह्मचारिणं दण्डम् एकं प्रयच्छति। यं दण्डं ब्रह्मचारी मन्त्रपूर्वकं गृह्णीयात् स च दण्डः दीर्घायुष्य निमित्तं वर्चो निमित्तं शुद्ध्यर्थं च गृह्यते। अन्यथा ब्रह्मचारी विद्या रक्षण निमित्तमपि दण्डं स्वीकुर्यात्। कतिपयाचार्याणां मतानुसारं दण्डस्य प्रयोजनं न केवलं मानवीय शत्रुभ्यः रक्षार्थं परन्तु भूत प्रेत दुष्ट शक्तिभ्यः परित्राणार्थम् अपि स्वीक्रियते। याज्ञवल्क्य स्मृति टीकायाम् अपि लिखति यथा गुरोः गो प्रचारणार्थं समिदाहरणार्थं वा दण्डं स्वीकुर्यात् इति। दण्डधारणमपि वर्णानुसारं विधीयते। यथा ब्राह्मणः पलाशदण्डं, क्षत्रियः उदुम्बरदण्डं, वैश्यः बिल्वदण्डं च गृह्णीयात्। दण्डस्य परिमाणम् अपि वर्णानुसारं विधीयते। ब्राह्मणस्य दण्डः तस्य केशपर्यन्तं, क्षत्रियस्य ललाटपर्यन्तं, वैश्यस्य नासिकान्तं च भवेत्। दण्डो अव्रणः सौम्यदर्शनो अनुद्वेगकरो अनग्निदूषितश्च भवेत्। प्रतीकात्मक कृत्यम् एतदतिरिक्तम् अन्यानि अपि कानिचित् कृत्यानि सम्पाद्यन्ते। यथा आचार्यः स्वाञ्जलौ जलं गृहीत्वा ब्रह्मचारिणः अंजलौ समन्त्रकं दद्यात्। एतत् कर्म शुचित्वस्य प्रतीकम्। नित्यं विधिवत् गायत्री मंत्रं जपेत्। सूर्य दर्शनं च कुर्यात्। यतो असौ सूर्यः सर्वकर्मणां साक्षीभूतः नित्यमपि सूर्याय जलतर्पणं कुर्यात्। यथोक्तम् आश्वलायनेन शुचित्व सिद्धये तस्य सावित्री ग्रहणो गुरुः अभिमन्त्र्य यथा वारी सिञ्चत्येव तदञ्जलिः। हृदयस्पर्शः। तदनन्तरम् आचार्यः शिष्यस्य दक्षिणस्कन्धदेशे हस्तं संस्थाप्य मम व्रते ते हृदयं दधामि इति मन्त्रं पठित्वा तस्य हृदयं स्पृशेत्। अस्मारोहणं। ततः ब्रह्मचारी अस्मारोहणं कुर्यात्। तस्य
प्रतीकं भवति अस्मावत् स्थिरो भव अथवा बलवान भव इति विद्यार्थित्वेन स्वीकरणम्। अतः परमाचार्यः विद्यार्थिनं स्वीकुर्यात्, तस्य कृत्यञ्च निर्दिशेत्। ब्रह्मचारिणः दक्षिणाहस्तं गृहीत्वा तस्य नाम पृच्छेत्। सोऽपि शिष्यः स्वनाम प्रतिपादनेन साकं गुरोरधीनतां स्वीकरोति। आदेशः। ततः आचार्यः शिष्यम् अग्निप्रदक्षिणं कर्तुं तत्र आहुतिदानार्थं च आदिशेत्। अन्यांश्च नियमान् आदिशेत्। ते नियमाः यथा दीवाशयनं मा कुरु, वाक्संयमनं कुरु, अग्नौ समिदाधानं कुरु इत्यादयः। सावित्रीग्रहणं। ततः परमाचार्यः विद्यार्थीनं सावित्रीमन्त्रं प्रयच्छेत्। सावित्रीग्रहणस्यार्थम् अपि श्रावयेत्। अस्य ब्रह्मचारिणः द्वितीयजन्मनि आचार्यः पितृस्थानीयो भवति, सावित्री च मातृस्थानीया भवति इति मनोरभिमतम्। आहवनीयाग्निः। गायत्री मंत्रोपदेशानन्तरं ब्रह्मचारी यज्ञाग्नौ आहुतिं प्रदद्यात्। तत्रापि समन्त्रकम् इदं कर्म कर्तव्यं। भिक्षाग्रहणं। ततः पश्चात् विद्यार्थी भिक्षाग्रहणं कुर्यात्। ब्रह्मचारिणः दैनन्दिन कृत्येषु एतद् अन्तर्भवति। उपनयन दिवसे ब्रह्मचारी प्रथमतः मातृप्रभृतिभ्यः निकटसम्बन्धिभ्यः भिक्षां याचेत। ब्राह्मण ब्रह्मचारी भवती भिक्षां देहि इत्युच्चारयेत्। क्षत्रियः भिक्षां भवती देहि, वैश्यः भिक्षां देहि भवति इति अनेन प्रकारेण भिक्षां याचेत। त्रिरात्रव्रतं। तदनन्तरं भिक्षार्थी दिनत्रयपर्यन्तं कठोरव्रतपालनं कुर्यात्। एतत् त्रिरात्रव्रतनाम्ना उच्यते। विद्यार्थी जीवनस्य कठोरम् अनुशासनम् अत एव प्रारभ्यते। क्षारभोजनं सर्वथा वर्जयेत्। भूमौ सहित मांसमद्यादीनां भोजनं दीवाशयनं वा न कुर्यात्। बुद्धि स्मृति प्रज्ञादीनां वृद्ध्यर्थं मेधाजननं कुर्यात्। मेधादेवीं च पूजयेत्। अयम् एकः सजीव संस्कारः यस्यानुष्ठानेन ब्रह्मचारी प्रज्ञावान् मेधावी बुद्धिमांश्च भवेत्। ब्रह्मचर्याश्रमस्य उपयोगिता। फलञ्च। ब्रह्मचर्याश्रमस्य उपयोगिता मुख्यतः वेदाध्ययन निमित्तं विद्यते। अस्मिन्नेव आश्रमे सः शिक्षितः भवति, शृङ्खलितश्च भवति। आश्रमस्यास्य किं फलमिति जिज्ञासायां निगदति भगवान् मनुः यत् योधिते अहन्यहन्येतां स्त्रीणि वर्षाण्यतन्द्रितः स ब्रह्म परमभ्येति वायुभूतः खमूर्तिमान्। अपि च तेनैव पुनश्चोक्तं यत् विधियज्ञा जपयज्ञो विशिष्टो दशभिर्गुणैः उपांशो स्यात् गुणः सहस्रो मानसः स्मृतः। अर्थात अस्मिन् आश्रमे विधियज्ञेन सह श्रवण मनन निधिध्यासन रूपकं जपयज्ञादिकम् अपि कुर्यात्। येनासौ ब्रह्मचारी नीतिनिष्ठः विद्वांश्च संभवेत् इति विषय संग्रहं क्रियते अस्माभिः। अस्मिन् पाठे धार्मिक परंपरायाम् आश्रम व्यवस्था सम्यक् विचारितः। आश्रम व्यवस्थासु ये चत्वारः आश्रमाः सन्ति तेषु ब्रह्मचर्याश्रमस्य महत्त्वं सम्यक् विचारितं वर्तते। तत्र पुनः आश्रम शब्दार्थ आश्रम भेदाश्च सम्यक् विलिख्य आश्रमेषु ब्रह्मचर्याश्रमः विविक्तः। ब्रह्मचर्याश्रमस्य कः कालः, तत्र च आश्रमे अस्मिन् के अधिकारिणः इत्यपि विमृष्टः। ब्रह्मचर्याश्रमस्य उद्देश्यानि कर्तव्यानि विवेचयन् तत्र च विद्याध्ययनार्थं भावि जीवनस्य निर्माणार्थं च आश्रमस्यास्य उपयोगिता विद्यते। धन्यवादः।